तन्नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्वता देव्याः कवचम् विनियोगः ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनिष्टच्छन्दः चामुण्डा देवता अङ्गन्यासोत्तमातरो बीजम् दिग्बन्धदेवता सत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पाठे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमल्लोके सर्वरक्षाकरन्द्रणाम् यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकम् देव्या सुकवचं पुण्यं तच्छृणस्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टे दिगोष्वाण्डेति चतुर्थकम् पञ्चमं स्कन्दमाकेति षष्ठं कात्यायनीति च सप्तमं कालरात्रेति महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नव दुर्गा प्रकीर्तिता उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निनादह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयाटा शरणं गता न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि येस्तु भक्त्या स्मृता नो नन्तेषां वृद्धिः प्रजायते एकां स्मरन्ति देवेशि रक्षते तान्न संशयः एकसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रे गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता एता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा दैव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् केटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीर्थं देवानां च हिताय वै नमस्ते स्म महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि राज्यां रक्षतु मामैन्द्री आज्ञेयामग्निदेवता दक्षिणे वदु वाराहि नैरृत्यां खड्गधारिणि प्रतीच्यां वारुणि रक्षे त्वायव्यां मृगवाहिनि ीच्यां पातु कौमारी वैशानां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे ततस्ताद्वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शमवाहना
विद्यया मेताग्रतः पातु विद्यया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिरीरक्षे तु मामोर्ध्वं व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षे व्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके काक्षी त्रिमुखं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवामहिः कण्ठे नलिकान्नलकूबरी स्कन्धयोर्ग्निनी रक्षेद्बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदण्डिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी क्षणौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा नूतना कामिकामेभ्यं गुदे महिषवाहिनी काट्यां भगवती रक्षे जाननी विन्ध्यवासिनी जङ्घे महाबला रक्षे सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलेषु श्री रक्षे पादाधस्थलवासिनी नखान्दौष्टाकराली च केशांशैवोर्ध्वकेशिनी रोमकूपेषु कौमेरी त्वदं वागीश्वरी तथा रक्तमज्जावसा मां धान्यस्थि मेधांसि पार्वती अन्त्राणि कालरात्रिश्च वित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामवेद्या सर्वसन्दिशो शुक्रं ब्रह्माणि मे रक्षेच्छायां चक्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत्प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयो रक्षतु माराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपदा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं प्रियस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदीच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं चिन्तयते कामं तन्तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामे स्वपराजितः वैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः
दैविकला भवेत्तस्य त्रैलोक्येष्व पराजितः जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लोता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्दिशम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजाः कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मानो नतिर्भवेद्राजस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तशदीचण्डे कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननम् तावत् तिष्ठति मे दिन्यां सङ्गते पौत्रपौत्रिके देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ वाराहपुराणे हरिहरब्रह्मविरचितम् देव्याः कवचम् श्रीजगदम्बार्पणमस्तु। अर्गलास्तोत्रम् ॐ अस्य श्री अर्गलास्तोत्रमण्डस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बाप्रीतये सप्तसती पाठाङ्गत्वेन पाठे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सदा नमोऽस्तु ते जय त्वं देवि चामुण्डे जय भूतातिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते मधुकैटभवित्रा विविधात्रि वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्णासि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि यतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं
रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरो रत्नविघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जलं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्प्रसंस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि सरस्वत्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुधानादसंस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणी परिसद्भावपूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोत्तामवर्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणी तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्दरः स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा ॐ वाराहपुराणे देव्यार्गलास्तोत्रम् श्रीजगदम्बार्पणमस्तु। कीलकम् अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बाप्रीत्यर्थम् सप्तसतीपाठाङ्गत्वेन पाठे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीयान्मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं चाप्य तत्परः सिद्धन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि भिद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु कर्च गुह्यं चकारसः समाप्तिर्न च पुण्यस्य तायभावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेवन्न संशयः कृष्णायां वा चतुर्दश्यामष्टं यां वा समाहितः ददाति प्रतिगृह्णादिनान्यतैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम्
योगिस्कीलां विधायैनां नृत्यं च परिसंस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं पापीह जायते नापमृत्युपशय्याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादिनयत्किञ्चित् दृश्यते ललनाजने तत्सर्वन्तप्रसादेन तेन जाप्यमिदं शुभम् सर्वैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्त्यरुच्यकैः भवत्येव समग्रापि तत प्रारब्धमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः ॐ देव्याः कीलकस्तोत्रम् श्रीजगदम्बार्पणमस्तु। तन्त्रोक्तं रात्रिसूक्तम् ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं भिवषत्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्यतियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्त्वमित्थं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधं च जगः स्वामी नीयता मच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ श्रीजगदम्बार्पणमस्तु। श्रीदेव्यथर्वशीर्षम्
त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्द आनन्दौ अहं विज्ञान विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्य पञ्चभूतानि अहमखिलं जगत् वेदोऽहम वेदोऽहम् विद्याहम विद्याहम् रजाहम रजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुदविश्वदेवैः अहं मित्रा वरुणा बुभौ विभर्मि अहमिन्द्राग्नि अहमस्विना बुभौ अहं सोमं दशष्टाहारं पोषणं भगं दधामि अहं विष्णुमुरक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं भविष्मते सुप्राव्ये ये यजमानाय सन्मते अहं राष्ट्रे सङ्गमने वशो रां चिकृषे प्रथमा अहं सुवेतरमस्य मोर्धन्ममयो निरप्स्वा अन्तः समुद्रे य एवं वेद स दैवीं संवदमाप्नोति हे देवा ब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मता तामग्निवर्णान् तपसा ज्वलन्ति वै रोचनीं कर्मफले सुदुष्टा दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाश्चरित्यै ते नमः जयन्त देवास्तां विश्वरोपा पशवो वदन्ति चारो मन्द्रे समोर्जन्दुहारा धेनुर्वागस्मानुपसुस्तुतयतु कालरात्रे ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं रक्षदुहितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्ठ दक्षया दुहिता तव मां देवा अन्वजायन्त भद्रा अमृतबन्धवः कमलाभद्रपाणिर्गुहासामातरिस्वा भ्रमिन्द्रः पुनर्गुहासकलामायया च पुरुषैषा विश्ववादादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमपाः सोमपाश्च
सैषायातु धाना असुरा रक्षांसि पिशाचा यक्षा सिद्धाः सैषा सत्वरदस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींसि कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यम् आवापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां निजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वेति होत्र समन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मयदयः शुद्धचेतसः ध्यायन्ति परमानन्दमयाज्ञानाम्बुराशयः वाङ्माया ब्रह्मशोष्ठस्मात्सहस्रं वक्त्रसमन्वितम् सूर्यो वामस्तोत्रबिन्दुसंयुक्तश्चा तृतीयकः नारायणेन संविश्रो वायुश्च आधरयुक्ततः इच्छेन वर्णकोढस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् शशनां सौम्यां वरदाभयहस्तकां तृणेनां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणि तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्दा लक्षा जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता आं दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारारणवतारिणीम् इदमथर्वशीर्षयोधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमध्यात्वायोर्चां स्थापयति स च लक्ष्यं प्रजत्वापि शोचासिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विस्मृतः दशवारं पठेद्यस्तु सद्यः पापैर्नमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निषीधे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिभायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति होमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति महामृत्युं तरति य एवं वेद इत्युपनिषद श्रीजगदम्बारपणमस्तु।
पदेषु चापरिघान् चोलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैश्रेणां सर्वाङ्गभूषावृताम् नीलास्वद्युतिवाशपाददशकाम् सेवे महाकालिकाम् यावस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्यः परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम् खण्डं शक्तिमसिञ्च चर्म जलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च ददते हस्तैः प्रसन्नानलाम् शैरभमर्जनीमिह महान् लक्ष्मीं सरोजस्थिताम् घण्टा शूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैरदतीं घनान्तविलसच्छीतां सुतुल्यप्रभा गौरीदेह समुद्भवां त्रिजगताम् आधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्किणी अक्षमालिकायै नमः ॐ मां माले महामाये सर्वशक्तिस्वरूपिणि चतुर्वर्गस्त्वयस्य तस्मान्मये सिद्धिता भव ॐ अविघ्नं कुरु माले त्वं गृह्णामि दक्षिणेकरे जपकाले च सिद्ध्यर्थं प्रसीद मम सिद्धये ॐ अक्षमालाधिपतये सुसिद्धिं देहि देहि सर्वमन्त्रार्थसाधिनि साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा ॐ ऐं क्लीं चामुण्डायै विच्छे अस्य मन्त्रस्याष्टोत्तरशतवारं जपेत् ॐ गुह्यादिगुह्यगोत्रे त्वं ग्रहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देवे तत्प्रसादान् महेश्वरी श्रीदुर्गायै नमः श्रीदुर्गा सप्तसती प्रथमः विनियोगः ॐ पुरमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः ध्यानम् ॐ खड्गं चक्रगदेषु चापमरिघान् चोलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैश्रीनयनां सर्वाङ्गभूषावृताम् नीलास्मद्युतिमाशपाददशकां सेवे महाकालिकां यामस्तौ सविते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ चण्डिकायै ॐ मार्कण्डेय उवाच सावर्णिशोयतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः
सावर्णस्तनयोरवेः स्वारो निषेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूस्वस्ते क्षितिमण्डले तस्य पालयदः सम्यक् प्रजापुत्राणि पौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धमति प्रबलदण्डिनः योनैरविशतैर्युद्धे कोला विध्वंसिविर्जितः ततः स्वपरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अवाद्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि शौरे ततः ततो मृगया व्याजेन स्वाम्यस्य भूपतिः एकाकीहयमारुह्य कामगहनं बलम् स तत्राश्रमद्राक्षीतुजोर्यस्य वेदसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितम् अस्सौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वा कृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैश्चैरसत्कृत्यैरर्वतः पाल्यते न वा प्रजाने सम्प्रधानो मे शूरहस्ते सदा मदः मम वैरिव संयातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं कुर्वन्तेत्य कुर्वन्त्यन्यमहीभृताम् असंयज्ञयशीलैस्तैः कुर्वद्भिः सततं व्यया सञ्चितासोऽपि दुःखेन चयन्कोऽसो गमिष्यति एतच्चादृच्य सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैषमेकं ददर्शसः स्पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोकैव कस्मात्त्वं दुर्मला इव लक्ष्यसे नित्याकर्ण्यवधस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच शतं वैश्य प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तस्य धनलोभात साधुभिः विहीनश्च धनैदारे पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाब्दबन्धुभिः सोऽहं न वेद्य पुत्राणां कुशला कुशलात्मिकाम् प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच निरस्तो भवान् लब्धैर्पुत्रदारादिवर्धनैः येषु किं भवतः स्नेहमनुबद्धातिमानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैषं त्यज्यमिदृष्टेऽहं धनलुब्धैर्निराकृतः पतिः स्वजनहासं सहादिते सेव मे मनः किमेतन्नामि जानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दोर्मनस्यञ्च जायते करोमि दीयन्नमनस्ते सुप्रीतिषु निष्ठुरम् मार्कण्डे उवाच ततस्तौ सहितौ विक्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः
कृत्वा दुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कदा काश्चित् चक्रतुर्भ्यस्य पार्थिवौ राजोवाच भगवन्त्वामहं द्रष्टुमिच्छामेकं वदस्य तत दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराजस्य राज्याङ्गे सकलेष्वपि जानतोऽपि यथा यस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रेदारे वृद्धे स्तथोज्झितः स्वजनेन च सन्त्यक्तस्ते सुहार्दी तथाप्यति एवमेष तथाहं च गावप्रत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहज्ञानियोरपि ममास्य च भवत्येषा विवेकान्नस्य मूढता ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयास्य महाभागयान्त्रिदैवं पृथक् पृथक् दिवाङ्गाः प्राणिनः केचित्रात्रा बन्धास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः यानि नो मनुजा सत्यं किन्तु तेन हि केवलम् अयोहिज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्रथोभयो ज्ञाने विशति पश्येतान् मलङ्गाञ्छावदन्तुषु स्वर्णमोक्षादृतान् मोहात्पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्रसा विलासा सुतान् प्रति लोभात्प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि मम तावत्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा अन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामविजेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगते तच्चराचरम् शैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च नैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् प्रवीति कथमुत्पन्ना सा कर्मा स्यास गिन्दिजा यत्प्रभावा च सा देवी यस्वरूपाय लुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बरा विसर्वाच नित्यैव सा जगन्मोर्धिस्तया सर्वमिदं सतम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्या प्रविधीयते योगनिद्रा यदा विष्णुर्जगत्ये कारणवीकृते आशीर्षे समवजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ शनाभिकमले विष्णोशितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनादनम् पुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं श्रीसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं भिगसत्कारस्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता
अर्धमात्रासिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्रीकं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमस्यन्ते च सर्वदा सृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतो स जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी जगतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमेश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्गिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वतिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सात्वं किं स्तूयसे मया जया त्वया जगत्स्रष्टा जगत्पाद्यतियो जगत् सोऽपि निद्रावसन्नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां प्रस्तोतुं शक्तिमान् भवेत् सात्वमित्तं प्रभावैश्वैरुदारै देवि संसुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ शिशुरुवाच एवं स्तुता तदा देवी कामसी तत्प्रवेदसा विष्णोः प्रबोधनार्थाय विहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदये व्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ तजगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे शयनातरः सदृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरप्रेक्षणा वक्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यायुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्रतिबलोर्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तौ प्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम मद्यावुवामपि किमन्येन वरेणातरेणावृद्धिहृतं मया ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोकताभ्यां भवितो भगवान् कमलेक्षणः आवां च हि न यत्रोरीसलिलेन परिप्लुता ऋषिर्वाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता त्यक्त्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेष समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या देव्यास्तु भोजः शृणु वदामि ते ॐ स्वस्ति श्रीमानकण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये प्रथमः श्रीजगदम्बार्पणमस्तु। द्वितीयः विनियोगः ॐ मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्षन्दः स
साकम्भरी शक्तिः दुर्गाबीजम् वायुस्तत्त्वम् यजुर्वेदस्वरूपम् श्रीमहालक्ष्मी प्रीत्यर्थम् मध्यमचरित्रपाठे विनियोगः ज्ञानम् परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे शैरवमर्दिनीमिह महालक्ष्मी सरोजस्थिताम् शतम् पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यम् पराजितम् जित्वा दशकलां देवानिन्द्रो भूर्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गदास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाविभवविस्तरम् सूर्येन्द्राग्निलेदूनायमस्य वरुणस्य च अन्येषाम् चाधिकारान् सर्वेवाधितिष्ठति स्वर्गान् निरागृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितम् सर्वममरारिविचेष्टितम् शरणम् च प्रपन्ना स्वोपधस्तस्य विचिन्त्यताम् इत्थन्निशम् देवानामजांसि मधुसूदनः चकारकोपम् शम्भुश्च भृगुणे कुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः यश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहस्तेजस्तच्चैक्यम् समगच्छत अतीव तेजसत्कोटम् ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगङ्करम् अतुलम् तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थम् तदभूर्नारी व्याप्तलोकत्रयम् दिश यदभूषा भवन् तेजस्तेन जायत तन्मुखम् याम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयो युग्मम् मध्यम् चैन्द्रेण च भवत वारुणेन च जङ्घोरोलितम् वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ कलङ्गुल्योर्गतेजसा वसूराम् च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयम् जङ्घे तथा पावकतेजसा प्रभौ च सन्तयोस्तेजस्रवणावनिलस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिव अदक्षमश्च देवानाम् तेजो राशिसमुद्भवाम् लोक्यमुदम् प्रापुरपरा महिषाधिताः ततो देवाददुस्तस्यै स्वानि स्वान्यायुधानि च शूलम् शूलादुनिष्कृस्य ददौ तस्यै पिनाकधृग चक्रम् च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खम् च वरुणः शक्तिम् ददौ तस्यै हुताशनः मारुतो दत्तवान् शापम् बाणपूरे तथेषु
वज्रमिन्द्रः समुत्पाट्य पुरुषादमराधिपः ततौ तस्यै सहस्राक्षो घण्टा वैरावदाद्गदात् कालदण्डाद्यमो दण्डम् पाशम् चाम्बुपदिर्ददौ प्रजापतिश्चाक्षमालाम् ददौ ब्रह्मा कमण्डलम् समस्तरोमकूपेषु निदरश्रीग्रीवाकरः कालश्च दत्तवान् खड्गम् तस्यै शर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्देवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुम् चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यम् च दंशनम् अमलारपङ्कजाम् मालाम् शिरःसुरसि चापराम् अरदज्जलधिस्तस्यै पङ्कजम् चाति शोभनम् हिमबाणवाहनम् सिंहम् रत्नानि विविधानि च वरावशून्यम् सुरयापानपात्रम् धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै दत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवीभूषणैरायुधैस्तथा सम्मानितानदोच्चै सारः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितम् नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभुः सकला लोका समुद्राश्च च कम्बिरे चचाल वसुधा चेरुः सकलाश्च महीधराः जयति देवाश्च मुदा तावोचः सिंहवाहिनी दुष्टभुर्मुनयश्चैना भक्तिनम्रात्मूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममराधयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तु हृदायुधाः आः किमेतदिक्रोधादाभाष्यमहिषासुरः अभ्यधावदतम् सप्तमशेषैरसुरैर्वृतः शतकर्षततो देवीम् व्याप्तलोकत्रयान्विषा पाराक्रान्त्या न दभुवम् किरीटोलिताम्बराम् शोभिताशेषपातालाम् मनुर्ज्यानुस्वनेरताम् दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थिताम् ततः प्रभवृते युद्धम् तया देव्या सुरद्विषाम् शस्त्रासै बहुधा मुक्तैरादिपिदधिगन्तरम् महिषासुरसेनाने चिक्षुराक्षो महाशुरः युधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानामयुते षड्भिर्दग्राक्षो महाशुरः अयुध्यतायुधानाम् च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरशिलो मा महाशुरः अयुतानाम् सतै षड्भिर्बास्कलो युयुधे रणे गजवादिसहस्रोभैरनेकैः परिवारितः कृतो रथानाम् कोट्या च युद्धे तस्मिन्न युध्यता विडालाख्ययुतानाम् च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुतशो रथनागहलैर्वृता युयुधः संयुगे देव्या सह तत्र महासुरा कोटिकोटिसहस्रे सुरथानाम् दन्तिनाम् तथा अयानाम् च कृतो युद्धे तत्राभून्महिषासुरः कोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुः शक्ति केचित् पासांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी तदस्त्राणि शस्त्राण्यस्त्राणि चण्डिका
लीलैव प्रतिच्छेदयजसहस्राशवर्षिणि अनायस्तानना देवी स्तूयमाना सुदर्शिनिः मुमोचासुरदेहे सुशस्त्राणस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुदशतो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु मुपासनः निःश्वासानुमुचे याश्रयुध्यमाना रणेऽम्बिका नैव सद्यः सम्भूता गणाशतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणासङ्घान् तथा परे मृदङ्गाश्रदैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्त्यवृष्टिभिः खड्गादिभिश्च सदसो निजघानमहासुरान् पातयामास दैवान्यान् घण्टासुरविमोहितान् असुरान् भूयिपाशेन बद्ध्वा चान्यानकर्षयत केचिद्विदाश्रितास्तीर्षैर्खड्गपादैस्तथा परे विपोतितानि पातेन गदया भुविशरते देवश्च केचिदुजरम्बुशलेन विसंहताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरासरोगेण कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्चिन्नग्रीवास्तथा परे शिरांशिपेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरेपेतुरुर्भ्या महासुराः एकबाह्पक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुद्धिताः न मृदुश्चापरे तत्र युद्धे तूर्यलया स्थिताः कबन्धाश्चिन्नशिरसः खड्गशब्दष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पतितैरथनागास्वैरसुरैश्यवसुन्धरा अगम्यासा भवत्तत्र यत्र भूषमहारणः सोडितौ गामहानद्यः सद्यस्तत्र पुषसृगुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यमसुराणाम् तथाम्बिका निन्ये शयन्यथा वह्निस्तृणदारुमहाचयम् सतसिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणामसूरिव विचिन्वति देव्या गणेशतैस्तत्र कृतम् युद्धम् तदासुरैः यथैषाम् तु सुर्देवा पुष्पवृष्टिमुचोदिवि ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयः श्रीजगदम्बारमणमस्तु। तृतीयः ॐ ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्यमहाशुरः सेनानीश्चिक्षुरः कोपाद्ययो योद्धुमताम्बिकाम् स देवीम् शरवर्षेणमवर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य क्षित्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैरन्तारम् चैव वाजिनाम् शिक्षेदतनुसद्योदजम् चातिसमुच्छ्रितम् विभिव्याद चैव गात्रेषु छिन्नधन्वानवासुगैः सच्छिन्नधन्वा विरधो हताशो हतसारथिः अभ्यधावतताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेण तीक्ष्णधारेण मूर्धनि
आजघानबुधे सभ्ये देवी मद्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं सकोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजो भीरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलमुञ्चत तच्छूलं स दधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं ममोचा तदेव्यास्तामम्बिकादृतम् हुङ्गाराभियतां भूमौ पातयामास निस्त्रवाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैः स विसाक्षिणत नरसिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैस्त्रिदसारिणा युद्धमानौ ततस्तौ तु तस्मान्नागान्महीङ्गतौ युधादेति संरब्धौ प्रहारैरतिदारुणैः ततो मेघाद्धमुत्पत्य निपत्य च मृगारिणा परप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे तेभ्यः शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्ध्वा गदापादैश्चोडयामास चोद्धतम् वास्कलम्भिं निपालेन बाणैस्ताम्रं तथान्धकम् उग्राश उग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा चक्षुशूलेन जघान परमेश्वरी विडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरण्यं नेयमक्षयम् एवं संक्षीयमाणे दुःस्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काश्चित्तुण्डप्रहारेण पुरक्षेपैस्तथा परान् लाङ्गूलताडितांशान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवरेणान्यान् पातयामास भूतले निपात्रप्रणमहानेकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं च प्रेततोऽम्बिका सोऽपि कोपान् महावीर्यः पुरक्षुण्डमहीतलः शृङ्गाभ्यां पर्वतानुश्चां चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णामहीतस्य वशीलयः लाङ्गूलेनाहदश्चाद्विप्लावयामास सर्वतः ऋतशृङ्गविभिन्नाश्च खण्डं खण्डयुर्घनाः श्वासानिलास्ताश्रसो निपेतुर्नभसोचलाः इति क्रोधसमात्मातमापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदाकरोत् सा चित्त्वा तस्य वैपासन्तं बबन्ध महासुरम् तत्याजमाहिषं रूपं सोऽभिवद्धो महावृधे ततः सिंहो भवः सद्यो यावत्तस्याम्बिका शिरः छिदद्धि तावत्पुरुषः खड्गपाणिरविश्यत तत एवाशु पुरुषं देवी चिक्षेदसायकैः तं खड्गचर्मणा साधं ततः सोऽभूर्महागजः करेण च महासिंहं तं च गर्ज जगर्ज च कर्षदस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् अवो पुनः पुनश्चैव दहासारुणलोचना ननर्द चासुरस्योऽभिरवीर्यमलोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान्
साचतां प्रहितांस्ते न चूर्णयन्ति शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम् देव्योवाच गर्ज गर्जक्षणं मूढमधुयावत्पिबाम्यहम् मया त्वयैव नेत्रैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैन मताडया ततः सोऽपि पदाक्रान्तस्तया निजमुखात्तदा अर्धनिष्क्रान्त एवासीदेव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः मया महाशिनादेव्या शिरश्चित्त्वा निपातितः ततो हाहा कृतं सर्वं दैत्यसैन्यं ननाशत प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुभुस्तां सुरादेवीं सह दिव्ये महर्षिभिः जगुर्गन्धर्वपतयो न मृदुश्चाप्सरोगणाः ॐ स्वस्ति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये तृतीयः श्रीजगदम्बार्पणमस्तु। चतुर्थः ॐ ऋषिर्वाच सक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तां दुष्टवः प्रतिनम्रशिरोधरांसा वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिल देवमहर्षिपूज्या भक्त्या नतास्मविदधातु शुभानिशालः यस्या प्रभावमतुलं भगवाननन्दो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीस्वयं सुकृतिनां भवने स लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सताङ्कुलजलप्रभवस्य लज्जा तां त्वां नतासमपरिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीरमसुरक्षय कारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्नज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं स भूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिः दुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिः दुर्विचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षादिभिर्मुनिभिरस्तसमस्तदोषैर्विद्याशिषा भगवती परमा हि देवी शब्दात्मिकासु विमलर्यजुषा निधानमुद्गीतरम्यपदपाटवतां च साम्नाम् देवी त्वयि भगवती भवभावनाय वाक्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटवारि हृदयेककृताधिवासा गौरि त्वमेव शशिमौलिकृतप्रतिष्ठा
ఈశసత్సహాసమవలం పరిపూర్ణచంద్రబింబానుకారి కనకోత్తమకాంతికాంతం అత్యద్భుతం ప్రహతమాతరుషా తథా విభక్తం విలోక్య సహసా మహిషాసురేణ దృష్ట్వా తు దేవి కుమితం రుగుటీకరాలముద్యక్ష సాంగసదృశచ్చ వియన్న సద్యః ణాన్మోచ మహిషస్తవతీవ చిత్రం కైర్జీవ్యతే హి కుపితాంతకదర్శనేన దేవి ప్రసీద పరమా భవతి భవాయ సద్యో వినాశయసి కోపవతీ కులాని విజ్ఞాతమేతదధునైవ యదస్తమేతన్నీతం బలం సువిపులం మహిషాసురస్య దేశం మదా జనపదేషు ధనాని తేషాం ధన్యాస్త వివృతాన్వృత్యదారా ఏషాం సదాభ్యుదయదాభవతి ప్రసన్నా ధన్యాని దేవి సకలాని సదైవ కర్మాణ్యత్యాకృత ప్రతిదినం సుకృతీ కరోతి స్వర్గం ప్రయాతి చ తతో భవతి ప్రసాదాల్లోకత్రయేపి ఫలదాననృ దేవి తేన దుర్గే స్మృతా హర్షభీతిమశేష జంతో స్వస్థై స్మృతామతమతీవ శుభాంగదాసి దారిద్ర్య దుఃఖ భయహారిణి కాల్పదన్యా సర్వోపకారకరణాయ సదార్థచిత్తా తేభిర్హతై జగదుపైతి సుఖం తదైతే కుర్వంతు రామ నరకాయ చిరాయ పాపం సంగ్రామ మృత్యుమధిగం నదివం ప్రయాంతో తేతి నూనమహితాన్వినహంస దేవి దృష్ట్వైవ కిం న భవతి ప్రకరోతి భస్మ సర్వాసురాదర్శయత్ప్రహిణోసి శస్త్రం లోకాన్ ప్రయాంతరపువోపి శస్త్రభూతాయ తిక్తం మదిర్భవతి తేషు హితేషు సాధ్వీ ఖడ్గ ప్రభానికర విస్ఫురణైస్తథోగ్రైః శూలాగ్రకాంతి నిబహేన దిశోసురాణాం యన్నాగతా విలయమం సుమతిందు ఖండయోగ్యాననంతవ విలోకయతాం తదేతత దుర్వృత్త వృత్త శమనం తవ దేవి శీలం రూపం తథైతద విచింతమతుల్యమన్యైః వీర్యం చ హంత హృతదేవ పరాక్రమాణాం వైరిష్వమి ప్రకటితైవ దయాత్రయేత్తం కేనోపమా భవతు తేస్య పరాక్రమస్య రూపం చ శత్రుభయకార్యతిహారి పుత్ర చిత్తె కృపా సమర నిష్ఠురతా చ దృష్టా త్వయ్యేవ దేవి వరదే భువనత్రయేపి త్రైలోకమేతదఖిలం రిపురాశనేన తన్వయా సమరమూర్ధనితేపి హత్వా నీతాదివం రిపుగణాభయమప్యపాస్తమస్మాకమన్మధుసురారి భవన్ నమస్తే శూలేన పాయి నో దేవి పాయి ఖడ్గేన చాంబికే దండాసనేన పాయి చాపద్యా నిస్వనేన చ ప్రాచ్యాం రక్ష ప్రతీచ్యాంచ చండికే రక్ష దక్షిణే బ్రాహ్మణేనాత్ర శూలస్య ఉత్తరస్యాం నదేశ్వరీ సౌమ్యాని యాని రూపాణి త్రైలోకే విచరంతి తే యాని చాత్యంత ఘోరాణి తై రక్షాస్తా భువం ఖడ్గశూలగదాదీని యాని తాస్త్రాణి తేంబికే కరపల్లవ సంగేని తైరస్మాన్ రక్ష సర్వతః ఋషిర్వాచ ఏవం స్తుతాసురే దివ్యై కుసుమై నందనోద్భవైః అర్చితా జగదాంధాద్రీ తథా గంధానులేపనైః భక్త్యా సమస్తై స్త్రిదశైర్దివ్యైర్ధూపైస్తు ధూపితా ప్రాహ ప్రసాద సుముఖీ సమస్తాన్ ప్రణతాన్ సురాన్ దేవ్యో వాచ ప్రియతాం త్రిదశాః సర్వై యదస్మత్తోభివాంఛితం దేవా ఊచుః భగవత్యా కృతం సర్వం న కించిద్ అవశిష్యతే యదయం నిహతః శత్రురస్మాకం మహిషాసురః యది చాపి వరోదేయస్త్వయాస్మాకం మహేశ్వరీ
संस्मृता संस्मृता तं नो हिंसेताः परमापदः यश्च वर्त्यस्त वैरेभिस्तां सोऽशक्त्यमलानने रसवित्तर्थविभवैर्धनदारादिसम्पदाम् वृद्धये स्मत्प्रसन्ना त्वं भवेता सर्वदाम्बिके शिशिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेतृत्वा भद्रकाली बभूवान्तर्हिता नृपा इत्येतत्कलितं भूपसम्भूता सा यथा पुरा देवी देव शरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी लक्षणः समयाख्यातं यथावत् कथयामि ते ह्रीं ॐ स्वस्ति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे पञ्चमः विनियोगः ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरीबीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् ॐ घण्टाशूलहलानिषङ्घमुसले चक्रं धनुःसायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगता महारभूता महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्जिनी शुराभ्यां सजीपतेः त्रैलोक्यैयज्ञभागाश्च हृदामदबलाश्रया तावेव शूयतां तद्वदधिकारं तथैन्दवम् कौबेरमतयाग्न्यं च चक्राते वरुणस्य च तावेव पवनर्भिं च चक्रदुर्बह्निकर्म च ततो देवा विनिर्भूता नष्टराज्याः पराजिताः कृताधिकारास्ति रसास्ताभ्यां सर्वे निराकृताः महाशुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् मयास्माकं वरो दत्तो यथा पत्सुस्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मदं देवा हिमवन्तं नगेश्वरम् कर्मस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततं नमः
कल्याण्यै प्रणतामृत्यै सिद्ध्यै पूर्ण्यै नमो नमः नैरृत्यै भूभृतां लक्ष्म्यै सर्वाण्यैते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः क्षितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः।
सुतासुरैः पूर्वमवेष्ट संस्थया तथा सुरेन्द्रेण दिनेषु सेविता करोदुसारः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिर्वाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमध्याययौतो ये जाह्नव्या नृपनन्दन सा ब्रवीतान् सुरान् शुभ्रोद्भवद्भिस्तूयते त्रका शरीरकोशतश्चास्या समुद्भूता प्रमीक्षिवा स्तोत्रम् अपैतत्क्रियते सुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भैरपराजितैः शरीरकोशाद्धृतस्याः पार्वत्या विस्तृताम्बिका कौशिकेति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काव्यास्ते श्रीमहाराज भासयन्ति हिमाचलम् नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काव्यसौ देवी गृह्यतां चासुरेश्वरा स्त्रीरत्नमपि चार्वङ्गी द्योतयन्तीति षष्टिषा सा तु तिष्ठति देव्येन्द्रतां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भाद्विते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातरश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीन्ददौ चाभ्यर्मालामम्लानपङ्कजाम् छत्रं ते वारुणङ्गेः काञ्चनस्वामि तिष्ठति तथायं चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्कान्तिदा नाम शक्तिरे सत्त्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याभिजातास्त समस्ता रत्नजातयः बह्निरपि ददौ तुभ्यमग्निशौचे च वाससे एवं दैत्येन रत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिर्वाच निशम्बेदि वचः शुम्भस्सहता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राह सक्षं मधुरया गिरा उवाच देवि दैत्येश्वरः शुम्भस्ते लोके परमेश्वरः दूतोऽहं प्रेषितस्तेन तत्सकाशमिहागतः
अव्याहदाज्ञः सर्वासुरः सदा देवयोनिषु निर्जिताखिलदैत्यादिः सदाः शृणुस्वतता मम त्रैलोक्यमखिलम् मम देवावशारुगाः यज्ञभागानहम् सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यानि शेषतः तथैव गजरत्नम् च तम् देवेन्द्रवाहनम् क्षीरोदमधरोद्भूतमश्वरत्नम् मम वरैः उच्चैश्रवसंज्ञम् तत्कलिपद्यसमर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि वय्येव शोभने श्रीरत्नभूतान् त्वाम् देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वाममानुजम् वापि निशुम्भमुरुविक्रमम् भजत्वम् चञ्चलापाङ्गिरत्नभूतासि वय्यतः परमैश्वर्यमतुलम् प्राक्षसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् रजा ऋषिर्वाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मितादगौ दुर्गा भगवती भद्रायेदम् धार्यते जगत देव्योवाच सत्यमुक्तम् त्वया नात्रमिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भोऽनुशुम्भश्चापि तादृशः किम् तत्रयप्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति पदागच्छतु शुम्भो त्रिशुम्भो वा महाबलः जित्वा किञ्चिरेणाद्रपाणिम् गृह्णातु मे लघु दूतौवाच अवलिप्तासि वैवन्तम् देवि ब्रूहि ममाग्रतः त्रैलोके कः पुमान् तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि किम् पुनस्त्रीत्वमेधिका इन्द्राद्या सकला देवास्तस्तुर्येषाम् न संयुगे शुम्भादीनाम् कथम् तेषाम् स्त्रीप्रयासि सम्मुखम् सा त्वम् गच्छ मयैवोक्त्वा पार्श्वम् शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्योवाच एवमेतत्फले शुम्भो निशुम्भश्चापि तादृशः किम् करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वम् गच्छ मयोक्तम् ते यदेतत् सर्वमादृतः तदा चक्ष्वासुरेन्द्राय सतयुक्तम् करोतु तत् ॐ स्वस्ति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये पञ्चमः श्रीजगदम्बार्पणमस्तु। षष्ठः समागम्य दैत्यराजाय विस्तराद् तस्य दूतस्य दत्त्वा क्रमाकर्ण्यासुरराट्टतः शक्रोधप्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशत्वम् स्वसैन्यपरिवारितः
ृष्टाङ्गेशाकर्षणविह्वलाम् तत्परित्राणदः प्रस्थित्यधिको तिष्ठते परः सहन्तव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिर्वाच तेनाग्रप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः ऋतसश्च सहस्राणामसुराणां धृतञ्जयौ स दृष्ट्वा तां ततो देवीं तुहिना जलसंस्थिताम् जगादोच्चैः प्रयाहेति मूलं शुम्भनि शुम्भयो न चेत् प्रीत्याद्य भवति मत्भर्तारमुपैष्यति ततो बलानया मे सहेशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहृतो बलवान् बलसंवृतः बलान् नयसि मामेवं ततः किं ते करोम्यहम् ऋषिर्वाच इत्युक्तः सोऽवत्तामसुरो धूम्रलोचनः ओङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अध क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तेक्षैस्तथा शक्तिपरस्वधीः ततो धृतसतः कोपात् कृत्वा नादं सुभैरवम् पपादासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्याञ्जघान समहासुरान् येषां चित्पादयामासनकैः कोष्ठानि केसरे तथा तलप्रहारेण शिरां श्रुतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मनः येन केसरिणा देव्या वाहनेनाधिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम् बलं स चैतं कृष्णं देवी केसरिणा ततः शुकोपदैत्याधिपतिः सुम्भस्थ स्फुरिताधरः आज्ञापयामास ततौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु येषेष्वा कृष्यवध्वा वा यदि वा संशयो युधे तदा शेषायुधैश्वरवैरसुरैर्विहन्यताम् तस्यां हतायां दृष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिका ॐ स्वस्ति श्रीमारिकण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये षष्ठः श्रीजगदम्बार्पणमस्तु। सप्तमः ॐ ऋषिर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्भासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्ट चापाशिधरास्तधान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं वशीवर्णमभूत्तदा
भ्रुरुटीकुटिलातस्य ललाटफलकादृतम् कालीकरालवदनाभिनिष्क्रान्ताशिपाशिनी विचित्रखट्वाङ्गहरानरमाला विभूषणा देवीचर्मपरिधाना सुष्टवांसादिभैरवा अतिविस्तारवदना जिह्वालललभीषणा निमग्नारक्तनयनादा पूरितलिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरा सैन्ये तत्र सुरारीणामभक्षय तदत्फलम् पाशिग्राहाङ्कुशग्राहयोधगण्डा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधम् दुरगैरथम् सारथिना सह निक्षिप्रवक्त्रे दशरैश्चर्वयन्त्यतिभैरवम् एकम् जग्राहकेशे सुग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरुसान्यमोदयत तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहर्षा दशरैर्मदितान्यपि बलिनाम् तद्बलम् सर्वमसुराणाम् दुरात्मना ममर्दा भक्षयच्चान्यानन्याश्चातालयत्तथा अतिशयानियता केचित् केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राह्यतास्तथा क्षणेन तद्बलम् सर्वमसुराणाम् निपातितम् दृष्ट्वा चण्डोऽभिरुद्रावताम् कालीपतिभीषणाम् सर्वर्षे महाभीमैरेवाक्षेमाम् महासुरः छादयामास चक्रैश्च मुण्डः चित्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभूर्यथा च बिम्बानि सुबहूनि घनोदरम् ततो जहासा तिरुषा भीमम् भैरवनादिनी कालीकरालवदना दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चाश्रकेशे सुशिरस्ते दासिनाच्छिनत अथ मुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपादयद्भूमौ सा खड्गा विहतम् वृषा हतशेषम् ददा सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेदे भयातुरम् शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः समिश्रमभ्येत्यचण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयम् शुम्भम् निशुम्भम् च हनिष्यसि शिशुर्वाच तावादीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाचकालीम् कल्याणी ललितम् चण्डिका वचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमः श्रीजगदम्बार्पणमस्तु। अष्टमः बहुलेषु च सैन्येषु चैतेषु सुरेश्वरः ततः कोपपराधीनचेताशुम्भप्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशः
अद्य सर्वबलैर्दैत्याशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यातस्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणाङ्कुलानि वै शतङ्कुलानि धौम्राणानिर्गच्छन्तु ममाज्ञया कालकादौ हृदा मौर्या कालिकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यासनैः पूरयामास धरणे गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृपा घण्टासनेन दण्डादमम्बिका चोपबृंहयत धनुर्जा सिंहघण्टानां नादापूरितलिङ्मुखा निनादैर्भीषणैः काले जिज्ञेभिस्तारितानना तन्निनादमुपसृत्य दैत्यसैन्ये चतुर्दिशम् देवी सिंहस्तथा काले सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् हवायामरशुम्भायामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां सधेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्कम्यद्रूपैश्चण्डिकायययोः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान्योध्वमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणीत्यभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमव्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडो परिसंसिता शङ्खचक्रगदा सार्वखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपय्या बिभ्रतो हरेः शक्तिः साव्याययौ तत्र वाराहीं बिभ्रती तनुम् नारसिंहेन्द्रसिंहस्य बिभ्रते सदृशं वपुः प्राप्ता तत्र सटा क्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिका ततो देवी शरीराद्धु विनिश्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूमजटिलीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन्यशुम्भं च दानवावति गर्भितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हविर्भुजः यूयं प्रयातपातालं यदि जीवितुमिच्छत बलावले पादधुजे भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाः पिशिते नमः यतो नियुक्तो दौत्येन तया देव्य शिवः स्वयम् शिवदूतीति लोकेऽस्मिन् सदः साख्यातिमागता
तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायने स्थिता ततः प्रथममेवाग्रे शरशक्तिश्च वृष्टिभिः उमर्षरुद्रतामर्षास्तान् देवी मम रारयः सा च तान् तैरितान् बाणान् चोलशक्तिपरस्वधान् चिक्षेदलीलया धुरा तदनुर्मुक्तैर्महेशुभिः तस्या कृतस्तथा काले शूलपातविदारितान् खड्वाङ्गपोथितां शारीं कुर्वती व्यचरत्पदा कमण्डलुतलाचे महत वीर्या नतौजसः ब्रह्माणि चाकरो शत्रून्येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यादिकोपना ऐन्द्री पुलिशपातेन शतशो दैत्यदानवाः ते दुर्विदारिताः पृथ्व्यां रुधिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्टाग्रक्षतवक्षसः वाराहमूर्त्यान्यपदं चक्रेण च विदारिताः नखैर्विदारितांस्तान्यान् भक्षयन्ति महासुरा नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुरा शिवदूत्यभिदूषिताः वेदः पृथिव्यां पलितांस्तां सभादात सा तदा इति मातृगणं क्रुद्धं वर्धयन्तं महाशुरान् दृष्ट्वा विपायैर्विविधैर्येषुर्देवादिसैनिकाः पलायनपदान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमव्याययौ क्रुद्धो रक्तबीजो महाशुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति वेदिन्या मर्त्रमाणो महासुरः युधे सदा पाणिन्द्रशख्या महासुरः ततश्चैन्द्रीश्रवज्रेण रक्तबीजमताडयत कुलसेनाहदस्याशु बहुशुश्रावसोढितम् समुत्तस्थुस्ततो योधा शत्रूपाशत्पराक्रमाः यावन्तः पलितास्तस्य शरीरादिरक्तबिन्दवः तावन्तः पुरुषा जाता सद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातादिभीषणम् पुनश्च वज्रपातेन चमस्य शिरो यदा वाहरक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेण निजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गतया दैत्यः सर्वा एवाहरत्पृथक् मात्रेणोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तोऽघस्तेन संशतशोऽसुराः तैश्चासुरा शक्सम्भूतैरसुरैः सकलम् जगत् व्याप्तमासीत्तरो देवा भयमाजगमुरुत्तमम् तां विषन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दोर्महासुरान् रक्तबिन्दोः प्रदीक्षत्वं वक्त्रेणानेन वेगिना
भक्षयन्ति च धरणे तदुत्पन्नान् महासुरान् एवमे सक्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रान् चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वादघानाथकृतया तत्र चण्डिकाम् रजास्या वेदनाञ्चक्रे गदा पातो निगामपि तस्याः तस्य देहाद्बहु सुस्राव शोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता यस्य रक्तपातान् महासुराः त्वां सखादात चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वस्त्रेण बाणैरशिभिरशिभिः जघानरक्तबीजम् तम् चामुण्डा पीतशोणितम् समपातमहि पृष्ठे शस्त्रसङ्घसमाहतः नीरस्तश्च महीपालो रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृपा तेषाम् मातृगणो जातो न नर्ता श्रृङ्गतोद्धतः ॐ स्वस्ति श्रीमारिकण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये अष्टमः श्रीजगदम्बार्पणमस्तु। नवमः ॐ राजोवाच विचित्रविदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेक्षाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकारशुम्भो यत्कर्मनुशुम्भश्चातिकोपनः ऋषिर्वाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरोऽनुशुम्भश्च हते सन्धेषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अग्रधावन्निशुम्भोतमुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः छन्दश्चौष्टपुटाः कृत्वा हन्तुम् देवीमुपाययुः आजगाम महावीर्यः शुम्भो विश्ववलैर्वृतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भरिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिमवर्षतोः चिच्छेदास्तान् शरास्ताभ्याम् चण्डिका सुशरोत्करैः आडयामास चाङ्गेषु शस्त्रौभैरसुरेश्वरौ निशुम्भो निशितम् खड्गम् चर्म चादाय सुप्रभम् अताडयन्मोढसिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेदचर्म चाप्यश्च चन्द्रकम् छिन्ने चर्मणि खड्गे न शक्तिम् चिक्षेपशोऽसुरः तामप्यस्यन्तः चक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भो दशूलम् जग्राहदानवः आयान्नम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत आविद्याधगताम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशु हस्तन्तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौ भैरपातयत भूतले
तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रययौ हन्तुमम्बिकाम् शरतस्थस्तथा तुच्चैर्विहीत परमायुधैः भुतैरष्टाभिरुतुरैर्व्याप्याशे सम्बभौ नभः तमायान्तम् समालोक्य देवी सङ्गमवादयत शब्दम् चापि धनुषश्चकारादेव दुःसहम् पूरयामास कगुहो निजघण्टाश्वनेन च समस्तदैत्यसैन्यानाम् तेजोपदविधायिनाम् ततः सिंहो महानादैश्याजिते महामदेः पूरयामास गगनम् कान्तथैव दिशो दशा ततः काली समुत्पत्य गगनम् श्यामताडयत पराभ्याम् तम् निनादेन प्राक्स्मयास्ते तिलोहिताः अट्टाट्टः सव शिवम् शिवदूते चकारः तैः शब्दैरसुरास्तेषु शुम्भः कोपम् परम् ययौ दुरात्मंस्तिष्ठतिष्ठे दिव्याजहाराम्बिका यदा तदा जयेत्यभिहितम् देवैराकाशसंसितैः शुम्भेनागत्तया शक्तिर्मुक्त्वा ज्वालातिभीषणा आयान्ति वह्निकूटा भासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिःश्वनो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्रयिताञ्छरान् चिच्छेदश्रुशरैरुग्रैश्वसहस्रशः ततः सा चण्डिका कृत्वा शूलेनाभिजघानतम् सतता विहतो भूमौ मूर्छितो निपपातः ततो विशुम्भः सम्प्राप्य चेतनामात्रकार्मुकः आजघानशरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनामयुतम् दरुजेश्वरः चक्रायुधेन क्षितिदश्चादयामास चण्डिका ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेददेवी चक्राणि स्वशरैः सायकांशतान् ततो निशुम्भो वेगेन गदामादाय चण्डिका अभ्रधावत वै हन्तुम् दैत्यसैन्यसमावृतः तस्यापतत एवाशु गदाम् चिच्छेदचण्डिका खड्गेन शितधारेण सशूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदया निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्कामतो देवी प्रहस्य सुरलवत्ततः शिरश्चिच्छेद खड्गेन ततो सा वहतद्भुवि ततः सिंहस्य घातोऽध्वम् दंष्टाक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूति तथा परा कौमारी शक्तिनिर्भिन्नाः केचिन्ने सर्वासुराः ब्रह्माणि मन्त्रभूतेन तो येनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः हेतुस्तथा परे वाराहेतुम् न घातेन केचिच्चोरीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाहृताः वज्रेण चेन्द्रियहस्ताग्रविमुक्तेन तथा परे केचिद्विनेशरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काले शिवदूते मृगाधिपैः ओ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नमः श्रीजगदम्बार्पणमस्तु।
दशमः ॐ ऋषिर्वाच ऋषम्भं बृहदं दृष्ट्वा भ्रातरं प्राणसंहितम् हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबले पादुष्टे त्वं मा दुर्गे गर्भमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनि देव्योवाच एकैवाहं जगत्यत्र तृतीया काममापरा पश्यैतादुश्च मय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्तादेभ्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्योवाच अहं विभूत्या बहुभिर्हरूपै यथा स्थिता तत्संवृतं वयैकैव तिष्ठाम्यादौ स्थिरो भव ऋषिर्वाच ततः प्रवृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् सर्वर्षैश्चितैः शस्त्रैः तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतीघानकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलेन योगोग्रहुङ्कारोच्चारणादिभिः ततः सरस्वतैर्देवीमाच्छादयतसोऽसुरः सामिलक्तुमिता देवी धनश्चिच्छेदचेशुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रम् च भानुमता अभ्रधावतदान् देवीम् दैत्यानामरिपेश्वरः तस्यापतत एवासु खड्गम् चिच्छेदचण्डिका धनुर्मुक्तैश्चैर्बाणैश्चर्म चाकृतरामलम् दैत्यश्चिन्नधन्वा विशारथिः जग्राहमुद्गरम् घोरमम्बिका निधनोद्यतः चिच्छेदापदधस्तस्य मुद्गरम् निशितैः शरैः तथापि शोभ्रधावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तञ्चापि सा देवी तलेनोरस्य ताडयत तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि सा निराधारायुधे तेन चण्डिका नियुद्धम् खेददा दैत्यश्चण्डिका च परस्परम् चक्रतुःप्रथमम् सिद्धमुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पाट्यभ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्रधावतदुष्टात्माचण्डिका निधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि सगता सुप्पपातोऽभ्याम् देवी शूलाग्रवीक्षतः शालयन् सकलाम् पृथिवीम् साध्विद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगस्वास्तवदेवापनिर्मलम् चाभवन्नवः उत्पातमेघास्रोल्काये प्रागासंसे समञ्जयुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भ
मनसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितम् जगुः अवादयंस्त दैवान्येन नृतुश्चाक्षरोगणाः बहुः पुण्यास्तथा वादासुः प्रभो भूत्तिवाकरः चञ्चलुश्चाग्रयश्चान्ता शान्तादिग्गजनिस्वनाः ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः श्रीजगदम्बार्पणमस्तु। एकादशः ॐ ऋषिर्वाच देव्याहदे तत्र महासुरेन्द्रे सेन्द्रासुरावन्ति पुरोगमास्ताम् कात्यायनीम् तुष्टपुरिष्टलाभा विकासिवक्त्राब्ज विकासिता साः देवे प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरि देवि चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतद्वाप्यायते कृष्णमलङ्घ्यवीर्ये ॐ वैष्णवे शक्तिरनन्तवीर्या विश्वस्य वीर्यम् परमासि माया सम्मोहितम् देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदाः श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते श्रुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी मुक्तिमुक्तिप्रदायिनी त्वं सुता सुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जलस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानाम् शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्थपरित्राणपरायणे सर्वस्याति हरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौसाम्भक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरेश्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे लघे कौमारीरूपसंस्थाने नारायणि नमोऽस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीदवैष्णवीरूपे नारायणि नमोऽस्तु ते गृहीतोऽग्रमः चक्रे दंष्टोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोऽग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोकत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले
मित्रप्राणहरे चैन्द्रिनारायणि नमोऽस्तुते शिवदूतेश्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रे महामाये नारायणि नमोऽस्तुते मेधे सरस्वतिवरे भूतिवाप्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते हये व्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितम् पादुरः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युभ्रमशेषासुरसूदनम् त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेना पूरया जगत सा घण्टा पातु नो देवि लापेभ्यो नः सुतानि वा असुरा शृग्वसा पङ्कचर्जितस्ते करोज्ज्वलः शुभाय खड्गो भवतु कञ्चुके त्वां नता वयम् रोगानशेषानपहंसि दुष्टा दुष्टा तु कामान् सकलानभीषान् कामाश्रितानान्न विपन्नराणाम् कामाश्रितायाश्रयतां प्रयान्ति एतत्कृतं यत्कदनन्त्वयाद्यमद्विषां देवि महासुराणाम् रूपैरनेकैर्बहुधात्मोदयम् यत्त्वामृके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु श्रुतात्मकन्या मम त्वगर्तेति महान्धकारे बिभ्रामयत्येतवतीव विश्वम् रक्षांसि यत्रोर्विशाश्च नागा यत्रारयोगस्य बलानि यत्र दावानलो यत्र तथाभिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिकाधारयसिह विश्वम् विश्वेश वन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नारिभीते नित्यै यथा सुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नया सूत्पातपाकजनितां शमोपसर्गान् प्रणतारां प्रसीदत्वं देवि विश्वातिहारिणी त्वयि लोकवासिनामीत्ये लोकानां वरदा भव देव्यो वाच वरदाहं सुरगणा वरय्यन्मलसेच्छता त्वं मृणध्वं प्रयच्छामि जगतामुपकारकम् देवाऊचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमस्मद्वैरविनाशनम् देव्यो वाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो विशुम्भश्चैवान्यामुत्पत्से ते महाशुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्णयिष्यामि वै प्रचित्तां सहनान् भक्षयन्त्याश्च तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति यानि कुसुमोपमाः ततो मां देव
देवताः स्वर्गे मर्त्यलोके च मानवाः सुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्यमरावृष्ट्यामलम्भसि मुनिभिः संस्कृता भूमौ सम्भविष्याम्यो निजा ततः शतेन नेत्राणाम् निरीक्षिष्याम्यहम् मुनीम् कीर्तयिष्यन्ति मनुजाः सताक्षीमिति माम् ततः ततोऽहमखिलम् लोकमात्मदेहसमुद्भवै भरिष्यामि सुरासाकैरावृष्टे प्राणधारकैः साकम् भरीति विख्यातम् तदा यास्याम्यहम् भुवि तत्रैव च वदिष्यामि दुर्गवाख्यम् महासुरम् दुर्गादेवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनाम् प्राणकारणात् तदा माम् मुनयः सर्वे स्वोष्यन्त्यानम् रमूर्तयः हेमादेवीति विख्यातम् तन्मे नाम भविष्यति यदारुणाकस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहम् भ्रामरम् रूपम् कृत्वा सङ्ख्येयषट्पदम् त्रैलोक्यस्य हिताधाय वदिष्यामि महासुरम् भ्रामरीति च माम् लोकाः सदा स्पोष्यन्ति सर्वतः इत्थम् यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहम् करिष्यामि निसंशयम् ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये एकादशः श्रीजगदम्बार्पणमस्तु। द्वादशः ॐ देव्योवाच देवस्तवैश्यमान्यत्यम् सोष्यते यः समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्य संशयम् मधुकैटवनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वधम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् तेषाम् दुष्कृतम् किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यम् न चैवेश्च वियोजनम् शत्रुतो न भयम् तस्य दश्युतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्त्ययनम् महत उपसर्गानशेषाम् स्तु महामारी समुद्भवान् तथापिविदमुत्पातम् माहात्म्यम् समयेन्मम यत्रैतत्पठ्यते सम्यग् नित्यमायतने मम सदा नमद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैतच्चरितमुच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजा यथा कृता प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः सर्वा बाधाभिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यम् तथा चोत्पत्तयः शुभाः
पराक्रमं च युद्धेषु जायते निर्भयः पुमान् नृपवः सञ्चयय्यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु दोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः समय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च निर्दृष्टं सुस्वप्नमुपजायते बालग्रहाविभूतानां बालानां शान्तिकारकम् सङ्घातभेदे च दृढां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलः निकलं बलम् रक्षो भूतपिशाचानां पठनादेवनाशनम् शर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्गधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैरवत्सरेणया प्रीते मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितय्यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्चयाश्च ब्रह्मर्षिभिकृताः ब्रह्मणा च कृतास्तासु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुजातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन श्रितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावा सिंहाद्यादस्य गो वैरिणस्तथा दूरादेव पलायन्ते स्मरतस्तरितं मम ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यता सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागमुजः सर्वे चक्रर्विनिहतारयः दैत्याश्रदेव्या निहते शुम्भे देवरिपौ युधि जगद्भिध्वंसके तस्मिन्महोग्रे कुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः एवं भगवती देवी सानित्या पुनः पुनः सम्भूय कुरुते भूपगतः परिपालनम् तैतन्मोहिते विश्वं चैव विश्वं प्रसूयते सायाचिता च विज्ञानं तुष्टारिद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रां समतिं धर्मे गतिं शुभाम् ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वादशः श्री
सर्वार्पणमस्तु। त्रयोदशः एवं प्रभावा सा देवी एदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराजशरणं परमेश्वरे आराधिता सैव गृणां भोगस्वर्गापवर्गला मार्कण्डेय उवाच इति तस्य पदः श्रुत्वा सुरतः शरणाधिपः प्रणिपत्यमहाभागं तमृशं संसितव्रतम् निर्वण्णोतिमहत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिलमाश्रितः स च वैश्यस्तपस्ते वे देवी सूक्तम् परम् जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिम् महीमहे अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यतां मारौ तन्मनस्तौ समाहितौ दरतुस्तौ बलिञ्चैव निजगात्रा सुरक्षितम् एवं समाराधयतोऽस्मिभिर्वर्षैरतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षम् प्राह चण्डिका देव्यो वाच यत्रार्थ्यते त्वया भूपत्रया च कुलनन्दन मत्तस्तत्प्राप्यताम् सर्वम् परितुष्टा ददामि ते मार्कण्डेय उवाच ततो वप्रेम्यभो राज्यमविभ्रंश्यन्यजन्मनि अत्रैव च निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् वप्रे निर्विण्डमानसः ममेत्यहमिति प्रार्थ्य सिंहविच्युतिकारकम् देव्योवाच स्वल्पैरहोभिर्नृपते सम्राज्यम् प्राक्षते भवान् हत्वा रिपुरस्खलितम् तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवामिव स्वतः सावर्णिको मनुर्नाम भवान् भूयि भविष्यति वैश्यवर्यत्वयायश्च वरोऽस्मत्तोऽभिवाञ्छितः तम् प्रयच्छामि संसिद्धे तव ज्ञानम् भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितम् वनम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवम् देव्या वरम् लब्ध्वा सुरता क्षत्रियम् शभः सूर्याच्चन्मसमासाद्य सावर्णेर्भविता मनुः एवम् देव्या वरम् लब्ध्वा सुरतः क्षत्रियम् शभः सूर्याच्चन्मसमासाद्य सावर्णेर्भविता मनुः क्लीम् ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये त्रयोदशः श्रीजगदम्बार्पणमस्तु। अथ तन्त्रोक्तम् देवी सूक्तम् ॐ नमो देव्यै महादेव्यै
प्रकृत्यै भद्रायै नियता प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृद्यै सिद्ध्यै कुर्मो नमो नमः नैहृत्यै भूवृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता
नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिरेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः स्थूलासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु शालः शुभहेतुरीश्वरी शुभानि भद्राणि गृहन्तु चापदः या साम्प्रतं चोद्धत दैत्यतापि तैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः श्रीजगदम्बारणमस्तु। रहस्यत्रयम् ॐ अस्य श्रीसप्तशतीरहस्यत्रयस्य ब्रह्मविष्णुरुद्रारिषयः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवता अनुष्टुप्छन्दः नमः दुर्गा महालक्ष्मीर्बीजम् श्रीशक्तिः ममाभीष्टफलसिद्धये सप्तशतीपाठान्ते पाठे विनियोगः राजोवाच भगवन्नवतारा मे चण्डिकाया स्वयोजिता एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यन्मया देव्या स्वरूपयेन वैद्विजा विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे ऋषिर्वाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप सर्वस्याद्या महालक्ष्मीस्त्रिगुणपरमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृष्णं व्यवस्थिता मातुलिङ्गं गदाकेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शूर्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमपरं तमसा केवलेन हि सा भिन्नाञ्जनशङ्का सा दंष्टाञ्चितवरानना विशालोचना नारी बभूव तनुमध्यमा खड्गपात्रशिरःखेटैरलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजा
साम्प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमाम् ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारीक्षुधातृशा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्नुते सुखम् कामित्युक्त्वा महालक्ष्मीस्वरूपमपरम् नृप सत्त्वाख्येनापि शुद्धेन गुणेनेन्द्रप्रभम् दधौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा सुरेश्वरी अथोवाच महालक्ष्मीर्महाकालीं सरस्वती युवां जनयतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनं स्वयम् हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन् विधे विरिञ्चेति धातरित्याह तन्नरम् श्रीः पद्मे कमले लक्ष्मीस्त्याह माता स्त्रियम् च ताम् महाकाले भारती कमितुने सृजतः सः एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठम् रक्तबाहुम् श्वेताङ्गम् चन्द्रशेखरम् जनयामास पुरुषम् महाकालीम् सिताम् श्रियम् सरुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः शास्त्री भासा स्वराक्षरा सरस्वती स्त्रियम् गौरीम् कृष्णम् च पुरुषम् नृपा जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शुभा एवम् युवतयः सद्यः पुरुषत्वम् प्रपेदिरे चक्षुष्मन्तो न पश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीम् महालक्ष्मीर्नृपत्रये रुद्राय गौरीम् वरदाम् वासुदेवाय च श्रियाम् स्वरया सह सम्भूय विरिञ्चोण्डमरीजनत बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानाधिकार्यजातमभून्नृप महाभूतात्मकम् सर्वम् जगत्स्थावरजङ्गमम् उपोषपालयामास तल्लक्ष्या सह केशवः महालक्ष्मीरेव मजाराजन् सर्वेश्वरेश्वरी निराकारा च साकारा सैव नानाविधानभृ नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् स्वस्ति श्रीमार्कण्डेय पुराणे राधानिकम् रहस्य श्रीजगदम्बार्पणमस्तु।